श्री गणपति स्त्रोत्र श्री गणेशाय नम नारद उवाच प्रणम्य शीर्षा देव गौरीपुत्र विनायक भक्तावास स्मरण नित्यम आयु काम सिद्धे प्रथम मकृतुंडम चेकदंत द्वितीयक तृतीय कृष्ण पिंगाक्ष गजोत्र चतुर्थक लंबोदर पंचम चम विकट सप्तम विघ्नराजेन्द्रम नवमं भालचंद्रं च दशमं तु ईनायकं एकादशं गणपतिम द्वारशं च गृणम् द्वादेद ना सन्देह न चे विघय तस्विधिकरनालभन पुत्र्थील पुत्रातिबते गतिपे गोत्र षी सेल संवत्म सिद्धि नात्र संचय अष्ट्राह्मण व्यवस्था लिखिवा यहाँ समर्पेत तस्द भविष्य प्रसादता श्री नारदुराण संकटनाशनमें सूत्रम संपूर्णम श्री गणपति अथर्वशीर्षम ओम गं गणपतये नमः ओम भद्रं करणीवि श्रुणुयाम देवाः भद्रं पश्ये माक्ष धीर्यजत्राः स्थिरै रंगे तुष्टुवा सत्नुभिः व्यशेम देवहितं यदायहुः ओ स्स्ति नईन्द्रो ऋद्रश्रवा स्वस्ति पूषा विश्वदा स्वस्ति नर्कश अजिषने स्वस्ति नो ओम ओं शांति शाति शांति ओम नमस्ते गणपत त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्व अववक्ता अवश्रोता अवधाता अवधाता अवाचानमशिष्यम अवपच्चाता अवपूरस्ता अवोत्तरात्ता अवदक्षिणत्ता अवचोधात्ता अवाधरात्ता माही पाहीं समतामयस्व चिन्मय नंदमस्व ब्रह्मय झिदनसीं प्रत्यक्ष ब्रह्मासी ज्ञानम विज्ञानसी

त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोसि नित्यं त्वं शक्तित्रयात्मनः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चंद्रमाः त्वं ब्रह्मभूतः स्वरोः गनादि पूर्व उच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दु लसितम् तारेण उक्तम् एतत्त्वं मनुस्वरूपम् पूर्व अकारो मध्यम रूपम् अनुस्वारः चान्त्य रूपम् बिन्दुः उत्तर रूपम् नादसंज्ञानम् संहिता संधि शैशा दर्शन विद्या गणकृषि निश्चित गायत्री छंदः गणपति देवता ओम गण गणपतये नमः एककदंताय विमहे वक्रतुंडा धीमह तोदंती प्रचोदयादकद पाशमकुशधधारिणम रदम च वरदम हस्तर्भ्राणम मूषकध्वज रक्त लंबोदरम शुपकर्णक रक्तवासम रक्तगन्धादीतांगं रक्तपुष्पै सुपूजित रक्ताकंपीन दीव जगत्कारणमच्युतम आविर्भूत चुष्टियादव प्रकृति पुरुषापरम एवं ध्याती योग निगि योगिना वर नमो व्रातपत नमो गणपत नम प्रथम नमस्ते स् लंबोदराकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्त नमो नम एक अथर्वशीर्षयोदि स ब्रह्मभूयाय कल्पते सर्व सर्वैर्न बाध्यते सुख सर्वतुख मेंदते सचम्हा सा पापा सायं साय धीयानों दिवस पाप नाशयतिियानों रात्रि पाप नाशयति साय प्रातः भवति भवति सर्वत्र धर्मार्थ काम पापभवतीियापविघनोति च विनदती इदं पतरव शीर्षं शिष्यायन देयम यो यदि मोहाता स्तितिः स पापीया भवति सहस्त्रावर्तनात् यम यम कामं वितेतं तमनेन साधयेत अनेन गणपतिम अविचिञ्चति स वाङ्मि भवति चतुर्तया मनष्यं जपति स विद्यावान भवति इत्यथर्वण वाक्यं ब्रह्मात्यावरणं विद्यात् न विभेति कथाचनेति यो दुर्वांकुरे यजति स वैश्रवनो पमो भवति यो लाजेर यजति स यशोवान भवति स मेधावान भवति यो मोदक सहस्रेण यजति स वांछित फलम वापनोति यह साध्य समीपे यजति स सर्वम लभते स सर्वम लभते अष्टो ब्राह्मण समग्रत्वा सूर्य वर्चसि भवति सूर्यग्रहे ग्रहे महानद्यम प्रतिमा सन्निद्ध वाद्यतो सिद्ध मंत्र भवति महाविज्ञात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्ध भवति स भवति य एवम वेद इत्यपि निषद ओम शांति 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 ओम गं गणपतये नमः ओम

थ नमः ॐ गं गणपतये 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 नमः ॐ गन् गणपतय नमः ॐ गन् गणपतय नमः ॐ गणपतय नमः ॐ गणपथय नमः ॐ गणपतय नमः ॐ गणपथय नमः ॐ गणपथय नमः ॐ गं गणपतये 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 नमः ॐ गन् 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 गणपतये नमः ॐ गणपतये नमः ॐ गणं गणपतय नमः ॐ गणं गणपतय नमः ॐ गणं गणपतय नमः ॐ गणं गणपतय नमः ॐ नमः ॐ ॐ गन् गणपतये नमः ॐ गन् गणपथय नमः ॐ गन् गणपथ नमः ॐ गन् गणपथय नमः ॐ गन् गणपथय नमः ॐ गन् गणपथय नमः ॐ गन् गणपथय नमः ॐ गणं गणपतय नमः ॐ गणं गणपतय नमः ॐ गणं गणपतय नमः ॐ गन् गणपतय नमः ॐ गणं गणपतय नमः ॐ गणं गणपतये नमः ॐ गन् गणपतये नमः

ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः गणपथये नमः ॐ गणं गणपतय नमः ॐ गन् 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 गणपथय नमः ॐ गन् गणपथय नमः ॐ गन् गणपथय नमः ॐ गन् गणपथय नमः ॐ गन् नमः ॐ नमः तये <tã> नमः entenderなんか... <tã>